ஸ்ரீ நமக ஹரி ஸ்ரீ துர்கா சப்த ஸ்லோகி இதை பாராயணம் செய்தால் ஆயுள் ஆரோக்கியம் ஐஸ்வர்யம் புத்திர சந்தானம் ஞானம் ஆகியவை உண்டாகும் ओमस्य श्रीदुर्गासप्तश्लोकिशोस्त्रमहामन्त्रस्य नारायणऋषिः अनुष्टुपादिनि चन्तांसि महालक्ष्मी महा महासरस्वत्यो देवताः श्रीजगताम्बा प्रीत्यर्थे जबे पाडे विनियोगः चेतां देवी भगवतीः सा पलाताकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि बीदिमसेष्टजन्तोः स्वस्थै स्मृता मदी मदीमदीव शुभां ददासे ददृत्यदुःखभयहारिणि कात्वदन्या शर्वोपकारकरणाय शदार्थचित्ता शर्वमङ्कलमाङ्कल्ये शिवे शर्वार्थशादिके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तु ते शरणागदीनार्थपरित्राणपरायणि सर्वस्यात्रिहरे देवि नारायणि नमोस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते देवी दुर्गा देवी नमोस्तु ते रोकान् शेषा न दुष्टान् कामान् त्वामाश्रितानां न श्रित्या ह्याश्रियतां प्रयान्ति सर्वापात प्रशमनं त्रैलोक्यस्य किलेश्वरी एवमेव त्वया कार्यम् अश्मत्वैरिविनाशनम्